यत्र सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् कर्मणे स्वस्ति भवन्तो ब्रवन्तो कर्मणे सूर्यान महोत्सव कर्मणे स्वस्ति भवन्तो ब्रवन्तो कर्मणे सूर्याः महोत्सव कर्मणे स्वस्ति भवन्तो ब्रवन्तो कर्मणे स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूजा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु अष्टो देवावसरः सोम्यासः तदत्रो देवी रजराश्रविष्टाः ते यज्ञम्बान् स्वर्गतः परस्तात् संवत्सरेण ममृतज्ञ स्वस्ति कर्मणऋद्धिं भवन्तो ब्रवन्तो कर्मरुध्यता महोत्सव कर्मणऋद्धिं भवन्तो ब्रवन्तो रुध्यता महोत्सव कर्मणऋद्धिं भवन्तो ब्रवन्तो रुध्यता ॐ रुध्यास्म हव्यैर्नमसोपसद्या मित्रं देवं मित्रधेयं नमस्तु अनुराधान् हविषा वर्धयन्तः जीवेम शरदस्वीराः त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागुंसि त्रीणि समनानि त्रयज्ञे लोका